ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र हलन्तपुल्लिङ्गप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र चतुस्त्रिंशः पाठः गतपाठः प्रवृत्तः। अस्मिन् चतुस्त्रिंशे पाठे सर्वादौ तावत् अस्माभिः तत्र ऋत्विकतद्धिकस्रगद्दिगूष्णिकञ्चयुजुकृञ्चाञ्च इति सूत्रे ये शब्दाः पठिताः तेषु शब्देषु किं किं तत् निपातितं वर्तते, यस्य निपातनाय पृथक्तया अथवा निपातनवशात् यत् कार्यं तत्र दृश्यते तस्य साधनाय पृथक्तया सूत्राणि न कृतानि इत्येतदर्थम् आदौ तु तत्र उक्तम् अलाक्षणिकमपि किञ्चित् कार्यं निपातनात् लभ्यते इति। अतः तत्र ऋत्विक दध्रिक स्रग उष्णिक अञ्चु युज् इत्येतेषु किं किं तत्र निपातितं भवति इत्येतस्मिन् विषये वयं तत्र पठितवन्तः। ततः तत्र युज् इति यः चकारान्तः शब्दः अस्माभिः स्वीकृतः वर्तते तत्र उक्तं मूले एव निरुपपदात् युजेः क्विन् नाम उपसर्गरहितः यः युज् इति वर्तते धातुः तस्मात् क्विन् इति प्रत्ययः निपात्यते तस्य कनौ इतौ भवतः। ततश्च क्विन्नन्तस्य प्रातिपदिकसंज्ञा भवतु इति एतदर्थं कृत्तद्धितसमासाश्च इत्यस्य सूत्रस्य तत्र अपेक्षा भवति। परन्तु कृत्तद्धितसमासाश्च इत्येतस्य कृते अपि कृतप्रत्ययान्तता वा तद्धितप्रत्ययान्तता वा समासो वा अपेक्षितः भवति। तर्हि अत्र येषु त्रिषु विषयेषु कः विषयः वर्तते इति तत्र जिज्ञासायां स्पष्टतां च कर्तुं तत्र क्विन् इति कृतप्रत्ययः भवति। तदर्थं कृताम् अधिकारः अथवा कृदधिकारः तत्र अष्टाध्याय्यां क्व वर्तते इत्येतत् वक्तुं तत्र सूत्रमारब्धं कृदतिङ् इति। तत्र उक्तं सन्निहिते धात्वधिकारे तिङ्भिन्नः प्रत्ययः कृतसंज्ञः स्यात् इति। तत्र सन्निहिते इति अर्थकरणमपि व्याख्यानादेव साध्यते। तत्र अधिकारद्वयं भवति। धातोरेकाचो हलादेः क्रियासंव्यवहारे यङ् इत्यत्रापि एकः धातोः इति भवति। तत्र सत्यापपाश इत्यनेन यः णिच् पठितः तस्य ण्यन्तस्य कृतसंज्ञा न स्यात् अथवा तस्य णिचः कृतसंज्ञा न स्यात् इति एतदर्थं तत्र सन्निहिते धात्वधिकारे नाम कृदतिङ् इत्यस्य समीपस्थः एव धातोः इति यः अधिकारः वर्तते तस्य विषये एव अत्र चर्च्यते इति। धातोः च अधिकारः आतृतीयाध्यायपरिसमाप्तिपर्यन्तः भवति परिसमाप्तिपर्यन्तं भवति इति अपि अस्माभिः तत्र चर्चितं। ततश्च सन्निहिते धात्वधिकारे तिङ्भिन्नः प्रत्ययः कृतसंज्ञः स्यात् इति तत्र सूत्रार्थः अस्माभिः दृष्टः। ततः क्विनः कृतसंज्ञा जाता तस्य वि इत्येव अवशिष्यते स्म। वि इत्यत्र इकारः उच्चारणार्थकः भवति इत्यपि ज्ञातं। ततः वेरपृक्तस्य इति सूत्रम् अग्रे अस्माभिः पठितं। तस्य अर्थः दृष्टः अपृक्तस्य वस्य लोपः स्यात् इति। ततः कृतद्धितसमासाश्च इत्यनेन प्रातिपदिकत्वं तत्र अस्माभिः कृदन्तत्वात् युज् इत्यस्य सम्पादितं। यद्यपि क्विन् तु सर्वलोपः भवति परन्तु तत्र
प्रत्ययलक्षणत्वेन तस्य तत्र उपस्थित्या कृदन्तत्वं सम्पाद्यते युज् इत्यस्य। अतः प्रातिपदिकसंज्ञा भवति। प्रातिपदिकसंज्ञायां तत्र अग्रे लक्ष्यं युङ् इति साधनीयम् इति कृत्वा युज् स इत्यवस्थायां तत्र युजेरसमासे इत्यनेन सूत्रेण नुम् इति आगमः अस्माभिः कृतः युज् इत्यस्य। तत्र उक्तं युजेः सर्वनामस्थाने नुम् स्यात् आसामासे इति। नाम युज् इति यः वर्तते तस्य सर्वनामस्थानसंज्ञके प्रत्यये परतः नुम् इति भवति, परन्तु असमासः तत्र गम्यमानः स्यात् इति एतदर्थम्। ततः तत्र नुमि सति युनजस्सु इति स्थितिः जाता। तत्र सुलोपः भवति हल्ङ्यादिना। हल्ङ्याभ्यो दीर्घात् सुतिस् पृक्तं हल् इत्यनेन तद्मूले एव उक्तं संयोगान्तलोपः। एवं खलु युनजस इति स्थितौ अयं यः जकारः वर्तते अन्ते तस्य लोपः भवति इति लोपानन्तरं युज् इति नैव युन् इति स्थितिः अस्माकं सविधे उपलब्धा भवति। युन् इति अस्याम् अवस्थायां तत्र कुत्वार्थम् अग्रिमं सूत्रमत्र आरब्धव्यं वर्तते। तच्च सूत्रम् अस्माभिः पठनीयं वर्तते। एतावान् विषयः अस्माभिः गते पाठे पठितः। तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। तदाह नुम् स्यादित्यादिना युन् ज् इति स्थिते प्रक्रियां दर्शयति। सुलोप इति परत्वात् पूर्वं नुमि ततो हल्ङ्यादिलोप इति भावः। संयोगान्तलोप इति जकारस्येति शेषः इति एतावान् व्याख्यायाः विभागः दृष्टः। अधुना तावत् अस्माकं कृते अस्माकं क्रमे तत्र हलन्तपुल्लिङ्गप्रकरणस्यास्य 35 पाठः अथवा 35तमः पाठः आरब्धो भवति। 35 अस्मिन् पाठे युन् इत्यवस्थायां कुत्वार्थं नाम कुत्वविधानार्थं तत्र अस्माभिः अत्र सूत्रम् अग्रिमम् अस्ति पठ्यमानं। तच्च सूत्रं वर्तते एवं क्विन् प्रत्ययस्य कुः इति। सम्यक् सूत्रे द्वे पदे स्तः। क्विन् प्रत्ययस्य इति एकं पदं भवति। इदं पदं षष्ठ्यन्तं भवति। षष्ठीविभक्तेः एकवचनान्तं भवति। कुः इति प्रथमान्तं भवति। प्रथमाविभक्तेः एकवचनान्तं तद् भवति। तत्र क्विन् प्रत्ययः यस्मात् सः क्विन् प्रत्ययः इत्यं विग्रहः वक्ष्यते व्याख्यात्रा। ततः पूर्वं कथयन्नस्ति सः नाम किं किम् अनुवर्तते अत्र, किं किं च अधिक्रियते, कथयति पदस्य इत्यधिकृतं। वयं पश्यन्तः स्मः त्रिपादी अस्ति एषः। अष्टमाध्यायस्य द्वितीयपादस्य 62तमं सूत्रमिदं भवति। सम्यक्। अतः तत्र पदस्य इत्यस्य अधिकारोऽपि अस्ति। अतः तस्मिन् अधिकारे इदम् अन्तर्भवति पदस्य। अग्रे कथयति झराञ्जषोन्ते इत्यतः अन्त इति अनुवर्तते। एवं किल। तस्मात् अन्तः इत्यस्य अनुवर्तनं भवति। किञ्च पदानाम् अनुवर्तनार्थं तु तत्र सिद्धत्वविचारः न क्रियते। नाम अनुवर्तनम् अस्माभिः स्वीक्रियते। सूत्रैः स्वकीयानि पदानि न प्रेष्यन्ते अथवा न च स्वीक्रियन्ते सूत्रैः। तत्तु अस्माभिः क्रियते। अस्माकं कृते तु
अध्येतॄणां कृते तु सर्वमपि समानं वर्तते, नाम सर्वमपि सिद्धं वर्तते, असिद्धत्वमिति किमपि नास्ति एव तत्र। एवं किल। अतः तत्र तस्मात् अन्तः इति अनुवर्तते। अग्रे कथयति तत्र क्विन् प्रत्ययस्य कुः इति अष्टमाध्यायस्य द्वितीयपादस्य 62तमं सूत्रमित्युक्तं खलु। सत्यम्, अत्रैव समीपे ऊनचत्वारिंशत्तमं सूत्रमिदं भवति, किं झलाञ्जषोऽन्ते अन्ते इति। ततः अन्ते इत्यस्य अनुवर्तनं युज्यते। अस्तु, क्विन् प्रत्ययस्य इत्यस्य विग्रहं दर्शयति ग्रन्थकारः। क्विन् प्रत्ययः यस्मात् सः क्विन् प्रत्ययः तस्य इति बहुव्रीहिः। यस्मात् क्विन् प्रत्ययः विहितः भवति, यथा युज् इत्येतस्मात् अस्माभिः क्विन् प्रत्ययः विहितो भवति। अतः तस्य यत्किमपि भविष्यति अत्र कार्यं यद्वक्ष्यते। कथयति इति बहुव्रीहिः। अग्रे कथयति क्विन्नन्तस्य इति तु नार्थः। क्विन् प्रत्ययान्तस्य एवम् अर्थः न स्वीकर्तव्यः। न, क्विन् प्रत्ययः यस्मात् विहितः तस्य, नाम क्विन् इति प्रत्ययस्य न, क्विन् यस्मात् विहितः, नाम यस्याः प्रकृतेः विहितः इति भावः। क्विन्नन्तस्य इति तु अत्र अर्थः न क्रियते। कथयति तथा सति यदि, नाम क्विन्नन्तस्य इति कथयामः यदि, तर्हि क्विनः कुः इत्येव ब्रूयात्, एवं खलु। तर्हि प्रत्ययग्रहणे तदन्तलाभः भवति स्म, एवं खलु। तदेव कथयति किं प्रत्ययग्रहणपरिभाषया क्विन्नन्तस्य इत्यर्थलाभः, नाम क्विन्नन्तस्य इति यदि विवक्षितं स्यात् तर्हि क्विनः कुः इत्येव सूत्रं करोति स्म, वा न वा। अतः तत्र लाघवमपि भवति स्म, परन्तु तथा सूत्रं न कृतवान्। सूत्रं कृतवान् क्विन् प्रत्ययस्य कुः इति। अतः तत्र क्विन् प्रत्ययस्य इत्येव अत्र विवक्षितं वर्तते, नाम क्विन् यस्मात् विहितः। क्विन् प्रत्ययः यस्मात् सः क्विन् प्रत्ययः इत्येव अत्र विवक्षितं वर्तते इति भावः। तदेव उक्तं खलु प्रत्ययग्रहणपरिभाषया, नाम यदि क्विन्नन्तस्य कुः इति विवक्षितं स्यात् तर्हि क्विनः कुः इति उक्ते सति प्रत्ययग्रहणे तदन्ताः ग्राह्याः इति कृत्वा क्विन् इति प्रत्ययः यः वर्तते तस्य ग्रहणे कृते क्विन्नन्तस्यापि अत्र ग्रहणं भवति स्म प्रत्ययग्रहणपरिभाषया, परन्तु तथा न कृतवान्। अतः अत्र क्विन्नन्तस्य इति न विवक्षितं वर्तते, परन्तु क्विन् यस्मात् विहितः सः एव अर्थः अत्र विवक्षितः वर्तते। अतः यस्मात् क्विन् विहितः तस्मात् प्रकृते तस्य एव तत्र कुत्वं भवति इति। मूले पश्यन्तु, व्याख्याता इङ्गितं करोति तदाह क्विन् प्रत्ययो यस्माद् इत्यादिना। मूले पश्यामः क्विन् प्रत्ययः यस्मात् तस्य कवर्गः अन्तादेशः स्यात् पदान्ते। यस्मात् क्विन् प्रत्ययः विहितः तस्य कवर्गोन्तादेशः, नाम तस्य अन्ते यः वर्तते तस्य स्थाने कवर्गः इत्याख्यः आदेशः भविष्यति, अयञ्च अन्तादेशः स्यात् पदान्ते, तस्य पदान्तत्वम् अपि अपेक्षितं स्यात्, एवं खलु इत्यस्ति। अस्माकं सविधे पदस्य अन्ते अस्ति एव वर्णः जकारः, किञ्च अस्मात् युज् इत्येतस्मात् क्विन् प्रत्ययोऽपि अस्माभिः विहितः वर्तते, एवं खलु। अतः यानि निमित्तानि अपेक्षितानि तानि सर्वाणि अपि सन्ति एव।
अत्र कुन् प्रत्ययस्य कुः इति कुत्वानन्तरम् अयं युन् इत्यत्र यः नकारः वर्तते तस्य स्थाने पञ्चमः ङकारः, यतोहि युन् इति अनुनासिकः तवर्गपञ्चमः वर्तते, न इति युन् न, तस्य स्थाने तादृशः एव ङकारः अनुनासिकः अथवा तदेव नाम यथासङ्ख्यपरिभाषया वा अयं तस्य स्थाने आदेशः भवति इति भावः। एवं किल। अतः तद् सूत्रार्थः अयम् अत्र सङ्गतः भवति। कुन् प्रत्ययः यस्मात् तस्य कवर्गः अन्तादेशः स्यात् पदान्ते इति कथयति। अग्रे कथयति नाम बहुव्रीहिः अत्र कुतः कृतः वर्तते एवं खलु। तद्विषये कथयति। बहुव्रीहेः प्रयोजनं तु घृतस्पृशब्दनिरूपणावसरे मूले एव वक्ष्यते इति। नाम अग्रे तत्र बहुव्रीहिः अत्र कुतः आश्रितः वर्तते, तस्य प्रयोजनं नाम क्विन्नन्तस्य कुत्वं कुतः न उच्यते। क्विन् यस्मात् विहितः तस्य कुत्वं भवतु इत्येव कुतः उच्यमानं वर्तते इति वयं तत्र घृतस्पृश इति शब्दनिरूपणावसरे कथयिष्यामः इति कथयति। अग्रे कथयति। कुरिति कवर्गो गृह्यते उदित्वात् इति। कुन् प्रत्ययस्य कुः इत्युक्तं खलु। नाम कुः तर्हि कः अयं कवर्गः का खा का घ ङ इति। कुतः उदित्वात्। तत्र अणुदितसवर्णस्य च प्रत्ययः इत्यत्र खलु पठितम्। अविधीयमानः अण उदित च इति कथयति। अणुदितसूत्रे अप्रत्ययः इत्येतद् अणैव सम्बध्यते न तु उदिता इति। नाम तत्र अविधीयमानः अण इति खलु उच्यते। तर्हि अविधीयमानः उदितपि उच्येत यदि, तर्हि अयं तु विधीयमानः उदित एव तर्हि वर्तते। कः कुः। तर्हि विधीयमानः यदि कुः अस्ति अयं, तर्हि स्वसवर्णान् कथं वा गृह्णीयात् वा न वा। स्वसवर्णान् यदि न गृह्णीयात् तर्हि युज् इत्यत्र जकारस्य स्थाने युन् जकारः नास्ति अधुना, युन् इति नकारस्य स्थाने पञ्चमः कवर्गस्य ङकारः कथं वा स्यात्। अतः तत्र उच्यते अणुदितसूत्रे अप्रत्ययः इत्येतत् अण एव सम्बध्यते। नाम अप्रत्ययः अर्थात् अविधीयमानः इति अर्थः यः आयाति अप्रत्ययः इत्यस्मात् तत्र तस्य सम्बन्धः अण एव वर्तते, न तु उदिता। कुतः। उदितकरणसामर्थ्यात्। एवं खलु। नाम उदितकरणं क्रियते तेषाम्, अतः कथयति। तेन कुरिति विधीयमानोऽपि सवर्णग्राहकः इति वा न वा। कुः इति यः विधीयमानः वर्तते, यथा प्रकृतसूत्रे विधीयमानः एव वर्तते। सः तु सवर्णग्राहकः भवत्येव। तद्विषये सः नियमः न प्रवर्तते। विधीयमानः यः उदितः अस्ति सः सवर्णानां ग्राहकः न भवति, अविधीयमानः एव उदितसवर्णानां ग्राहकः भवति इति उदितः विषये नास्ति, अणः विषये एव वर्तते। तत्र कारणमुक्तं नाम उदितकरणसामर्थ्यात्, अन्यथा तस्य उदितकरणत्वस्य अपेक्षा एव नास्ति। किमर्थं तत्र उदितकरणत्वं तस्य कर्तव्यं।
यदि सः सवर्णानां ग्रहणमेव न कुर्यात्। अग्रे कथयति ननु नकारस्य कुत्वे का खा गा घा ङाः पञ्चापि पर्यायेण प्राप्नुयुः। एवं खलु नकारः अस्ति तस्य स्थाने पञ्च एते कर्तव्याः। नाम तस्य स्थाने कुत्वमिति उच्यमानं वर्तते। कुत्वञ्च नाम एकस्य एव नाम न वर्तते। क ख ग घ ङ एते पञ्च सन्ति। कथयति स्थानतः आन्तर्यस्य पञ्चसु अपि अभावात् इति। स्थानतः सामीप्यं तु केनापि सह नास्ति। कस्य? नकारस्य। लृतुलसानां दन्ताः अकुः विसर्जनीयानां कण्ठाः। एवं खलु। कथयति स्पृष्टप्रयत्नतः आन्तर्यस्य पञ्चसु अपि अविशिष्टत्वात्। स्पृष्टः यथा नकारः वर्तते तद्वद् कवर्गे विद्यमानः पञ्च अपि स्पृष्टप्रयत्नवन्तः वर्तन्ते। अतः कः आगच्छेत्? यदि आभ्यन्तरप्रयत्नः एव यदि यत्र स्वीकृतः तर्हि पञ्च अपि प्राप्ताः भवन्ति खलु। कथयति घोषसंवारनादवता अल्पप्राणवता च नकारेण गकारस्यापि आन्तर्यसत्वात् इति। नाम यथा घोषः, संवारः, नादः, अल्पप्राणः च नकारः वर्तते मानवः, तद्वत् गकारः अपि वर्तते खलु। घोषः, संवारः, नादः, अल्पप्राणः च। अतः गकारः अपि अस्य स्थाने भवेत् बाह्यप्रयत्नसाम्यं पुरस्कृत्य। अतः नस्येति मूले पश्यन्तु। नस्य कुत्वेन अनुनासिको ङकारः इति। कथयति नासिकास्थानतः आन्तर्यादिति भावः इति। नाम नासिकास्थानतः आन्तर्यं वर्तते। अतः यथा सः अनुनासिकः वर्तते नकारः तद्वद् अस्य स्थाने ङकारः एव भवति इति। एवं खलु। अतः अन्ये निरनुनासिकाः व्यावृत्ताः भवन्ति। नाम तेषां व्यावर्तनं भवति, नाम निवृत्तिः भवति। अनुनासिकः यः वर्तते सः तु प्रवृत्तिम् अर्हत्येव, तस्य तु प्रवृत्तिः भवत्येव। अतः ङकारः अत्र आगच्छति। युङ् युङ् इति तत्र प्रथमाविभक्तेः एकवचने इदं रूपं सिद्धं भवति। समीचीनम्। कथयति युङ् इति अग्रे कथयन्नस्ति। युजिरयोगे रुधाधिः युनक्ति इति युङ्। नाम रुधादिगणस्थः अयं धातुः अत्र गृहीतः वर्तते। युनक्ति यः सः युङ् भवति। यच्च रूपम् अस्माभिः साधितम् अधुनैव। अथ औजसादिषु विशेषणाः नश्चेति। औजस् एते ये वर्तन्ते अन्ये प्रत्ययाः अथवा अन्याः विभक्तयः तासु परतः तत्र प्रक्रियां दर्शयति। तर्हि द्विवचने किमस्ति? युनज् औ युनज् अस्। एवं खलु। यतः सर्वनामस्थाने परतः नुम् अपि स्वीकर्तव्यः, नुम् भविष्यति केन? युजेरसमासे इत्यनेन। कथयति नश्चेति। युनज औ युनज अस् इत्यवस्थायां कथयनस्ति मूले नश्चापदान्तस्य झलि इति नमोनुस्वारः। एवं खलु। इति कथयति युजेरसमासे इति विहितस्य इति शेषः। नाम तेन विहितः यः नकारः अथवा नुम् तस्य विहितस्य नुमः अनुस्वारो भवति इति।
एवं किल। ततः तत्र कथयति परसवर्णः इति मूलयुक्तं पश्यन्तु। परसवर्णः स्थितिः का जाता अनुस्वारानन्तरं युं ज औ अनुस्वारस्य यै परसवर्णः इत्यनेन परसवर्णः भवति। कथयति अनुस्वारस्य यै परसवर्णो ञकारः, एतेन ञकारः आगत्य तिष्ठति। यु ञ ज औ युञ्जौ इति लभ्यते। नासिकास्थानतः आन्तर्यात् इति भावः। नाम ञकारः एव तत्र परसवर्णत्वेन भवति, यतोहि नकारः अनुनासिकः इति कृत्वा तत्र नकारः अनुनासिकः इति कृत्वा तस्य स्थाने अनुस्वारः आगतः, अनुस्वारः नासिकास्थानवान् भवति, अतः तस्य स्थाने परसवर्णत्वेन अपि जकारे जकारः यस्मिन् वर्गे वर्तते, कस्मिन् वर्गे च वर्गे, तस्य वर्गस्य अनुनासिकवर्णः एव परसवर्णत्वेन लभ्यते। तदिदम् अस्माभिः सन्धिप्रकरणे विस्तरेण दृष्टं। विविधानि उदाहरणानि च आदाय दृष्टः परसवर्णः। अस्तु, कथयति तेन युञ्जौ इति सिद्धं, नाम द्विवचने युञ्जौ इति रूपं सिद्धं भवति। बहुवचने एवमेव प्रक्रिया अस्ति, युञ्जः इति रूपं। सम्बोधने हे युञ्जौ, हे युञ्जः, यथा प्रथमा विभक्तिः साधिता खलु, तद्वदेव सम्बोधने अपि वर्तते। द्वितीयायाम् एकवचने युञ्जम् एवं खलु, द्विवचने युञ्जौ, बहुवचने तु नुमागमः न भवति इति स्मर्तव्यम्। कुतः? सर्वनामस्थाने परतः एव नुमागमः भवति, अतः तत्र तु युजस् सस्य ऋत्वे विसर्गसति युजः इति रूपं सिद्धं भवति। एवं किल। ततः परन्तु युञ्जौ इति इतोपि एका पङ्क्तिः अस्ति। कथयति नन्विह ञकारस्य झलिपरे चोः कुः इति कुत्वं कुतो न स्यात्। एवं खलु, युञ्ज औ इत्यवस्थायां कुत्वं कुतो न स्यात्, कस्य? ञकारस्य। एवं किल। झलपर्कत्वं वर्तते, चवर्गस्य कवर्गः स्यात् झलिपदान्ते च इत्युच्यते, अस्मात् परतः झल् वर्तते। चोः कुः इति सूत्रं च अस्माभिः अचिरेण पठिष्यते। तर्हि तेन कुत्वं यदि स्यात् तर्हि च छ झ झ ञ क ख ग घ ङ, अस्य स्थाने ङकारः भवति स्म। एवं किल। ङकारद्वयं द्विवचने श्रूयेत तर्हि युङ औ युङौ, परन्तु तत्तु अनिष्टं। तदेव कथयति इति कुत्वं कुतो न स्यात् इत्यतः तस्येति मूले पश्यन्तु। तस्य चोः कुः इति कुत्वन्न, तस्य असिद्धत्वात् चोः कुः इति कुत्वन्न। एवं किल। त्रिपाद्यामपि पूर्वं प्रति परशास्त्रम् असिद्धं भवति इति खलु उच्यते। अत्र मूलावस्था वस्तुतः नुम् इति वर्तते खलु। नुमः स्थाने अस्माभिः अनुस्वारः कृतः वर्तते। केन? नश्चापदान्तस्य झलि इत्यनेन। तत्त्रिपाद्यां को अस्ति? अष्टमाध्यायस्य तृतीयपादस्य 24तमं सूत्रं भवति। तावदेव। अत्रैव अनुस्वारस्य यै परसवर्णः इत्यपि भवति। तत् चतुर्थे पादे 58 सूत्रं भवति अनुस्वारस्य यै परसवर्णः। अतः अनुस्वारविधानमपि परसवर्णविधानमपि त्रिपाद्यां चोः कुः इति सूत्रापेक्षया परं वर्तते। अतः त्रिपाद्यामपि पूर्वं प्रति परशास्त्रम् असिद्धं भवति। वा न वा? तर्हि चोः कुः इत्यस्य दृष्टौ न तु अनुस्वारः वर्तते, न च परसवर्णः एव वर्तते। तस्य दृष्टौ तु तत्र नकारः एव वर्तते, यः युजेरसमासे इत्यनेन नुम् रूपेण विहितः वर्तते।
वानवः। तथा चेत् नकारः तु चवर्गेनान्तर्भवति, अतः चोः कु इत्यस्य प्रवृत्तिः न भवति, अतः युञ्जौ इत्येव तत्र प्रयोगः साधुः इति बुद्धौ स्थापनीयम्। समीचीनम्। अग्रे कथयति। तर्हि द्वितीयाविभक्ते बहुवचनं यावत् अस्माभिः रूपाणि साधितानि, तृतीयाविभक्तेः एकवचने अपि नुमागमः न भवति। इतः परं नुमागमः न भवत्येव, यतोहि सर्वनामस्थाने प्रत्यये परतः एव भवति नुमागमः। अतः अस्तु, ततः कथयति अग्रे किं कथयति, युग्भ्याम् इति कथयति। मूले उक्तं खलु, मूले युञ्जं, मूले युञ्जौ युञ्जः, युञ्जं युञ्जौ युजः युजा, युग्भ्याम् इत्यादि युग्भ्याम् इति दत्तं। कथयति स्वादिषु इति पदत्वात् जकारस्य गकारः इति भावः, एवं खलु। स्वादिषु सर्वनामस्थाने इत्यनेन सूत्रेण तत्र पदान्ते भवति कः, जकारः, अतः तस्य पदान्ते विद्यमानस्य जकारस्य स्थाने पठिष्यमाणेन सूत्रेण चोः कुः इत्यनेन कुत्वं भवति। कुतः, पदान्ते लभ्यते, अतः एवं किल। अतः कुत्वे सति युग्भ्याम् इति रूपं सिद्धं भवति। बहुवचने युग्भिः, चतुर्थी युजे युग्भ्यां युग्भ्यः, पंचमी युजः युग्भ्यां युग्भ्यः, षष्ठी युजः युजोः युजां, सप्तमी युजि युजोः युक्षु, एवं किल। तत्र खरिपरिजलाञ्चरः स्युः सप्तमी बहुवचने कथयन् अस्मि। युजित्यस्य गकारः आगच्छति झल् भूतः, तस्य स्थाने खरिचैत्यनेन चर्ते सति ककारः लभ्यते, अतः युक् सु षत्वम् आदेशप्रत्ययोः इत्यनेन युक्षु युक्षु इति सप्तमी विभक्तेः एकवचने रूपं तत्र सिद्धं भवति, युक्षु इति। व्याख्यात्रापि एकमेव रूपं तत्र दत्तं, यत्र विशेषः वर्तते युक्षु इति कथयता। समीचीनम्। इदानीम् अग्रे किमुच्यते तत् पश्यामः। इदानीं युजेरसमासे इति सूत्रस्य असमासे इति दलप्रयोजनं कथ्यते। नाम असमासे इति कुतः उक्तं, नाम समासे एव खलु भवति अयं तत्र नुमागमः। समासः चेत् नुमागमः न भवति, असमासे एव भवति। तत्तु अस्माभिः उदाहरणं दृष्टं, युङ् युञ्जौ युञ्जः इत्यादीनि उदाहरणानि साधितानि। वानवः तदेव अग्रे कथयति, आरभते। कथयति असमासे इत्यस्य व्यावर्त्यं सुयुज् शब्दं, व्यावर्त्यं नाम यत्र न भवति। असमासे इति निषेधकारणात् यत्र अयन्नुं न भवति। कथयति व्यावर्त्यं सुयुजशब्दं कथयिष्यन् तत्र विशेषमाह। सुयुजशब्दः कथयिष्यते, तत्र कः विशेषः वर्तते तं विशेषं कथयति इति भावः। किं सूत्रं वर्तते, चोः कुः इति। चोः इति प्रथमं पदं भवति, षष्ठ्यन्तमिदं भवति, षष्ठीविभक्तेः एकवचनान्तं भवति। कुः इति तु तत्र प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति, एवं किल। प्रकृते कथयति, पश्यन्तु, झलो झलि इत्यतः झलि इत्यनुवर्तते व्याख्याता।
तस्मात् झलि इत्यस्य अनुवर्तनं भवति। पदस्य इत्यधिः कृतं पदस्य इत्यस्य च अधिकारः अत्र वर्तते एव। एवं खलु। ततः स्कोः संयोगाद्योरन्ते च इत्यतः अन्ते इति च अनुवर्तते, तस्मात् तस्य अनुवर्तनम् अस्ति। तदाह सूत्रार्थं कथयति चवर्गस्येति मूले द्रष्टव्यम्। चवर्गस्य कवर्गः स्यात् झलि पदान्ते च निमित्तद्वयं भवति। यस्य च वर्गस्य कवर्गः विधेयः सः च वर्गः पदान्ते स्यात् अथवा तस्मात् च वर्गात् परतः झल् प्रत्याहारस्थः वर्णः स्यात्। झलपि परतः स्यात् पदस्य अन्ते अपि इदं स्यात् इति चेत् तथा न। झल् परतः भवेत् अथवा पदस्य अन्ते तत्र अयं च वर्गः स्यात्। सम्यक् कथयति इति कुत्वं तावत्पर्यन्तं तु नेष्यति। ततः पूर्वं व्याख्याता कथयन् अस्ति, ननु चोः इत्यत्र उकारस्य उपदेशाभावात् इत्वाभावेन उदित्वाभावात् कथम् इह सवर्णग्रहणम् येत् न। एवं खलु। आक्षिप्तं पक्षी यः वर्तते तेन आक्षिप्यते नाम चोः इति उकारस्य उपदेशाभावात्, नाम यः उकारः वर्तते सः तु उपदेशः नास्ति तत्र। यतोहि सः तु चुः नाम उदाहरणेषु विद्यमानः चकारः अत्र उच्यमानः चवर्गः अत्र उच्यमानः वर्तते, न तु अयं चु इति अस्य उपदेशः तु न क्रियमाणः वर्तते खलु। अस्य उपदेशः न क्रियमाणः वर्तते, न च अयं विधीयमानोऽपि वर्तते। वस्तुतः विधीयमानो वा स्यात् अविधीयमानो वा स्यात् तत्र क्लेशः नास्ति, यतोहि उदितः विषये सः विषयः एव न सम्बध्यते अविधीयमानः इति अचिरेण एव अस्माभिः उक्तम्। किन्तु कथयति किं कथयति अवधानेन पश्यन्तु। चोः इत्यत्र उकारस्य उपदेशाभावात् इत्वाभावेन, नाम उपदेशत्वमेव नास्ति तर्हि इत्वमपि अत्र न स्यात्। कथयति उदित्वाभावात्, नाम इत्वाभावः नाम इत् संज्ञाभावः, इत् संज्ञा अस्य नास्ति। कुतः उपदेशः नास्ति अयं तु क्वचित् कस्मिंश्चित् शब्दे तत्र उपयुज्यमानः यः चकारः वर्तते अथवा चवर्गो वा वर्तते तस्य विषये इदम् उच्यमानं वर्तते। वस्तुतः चवर्गः इति वक्तुं न शक्येत, यतोहि अस्य आक्षेपानुसारं तु चवर्गः वक्तुं न शक्यते, चकारः एव ग्राह्यः अथवा चु इत्येव ग्राह्यः, च उचु। यतोहि उपदेशः नास्ति तर्हि तस्य उकारस्य इति संज्ञा अपि न भवति। तदेव कथयति उपदेशाभावात् इत्वाभावेन उदित्वाभावात्, नाम इत्वं नास्ति, इति संज्ञा नास्ति, इति संज्ञा उकारस्य नास्ति यदि तर्हि, यतोहि इति संज्ञा केन वक्तव्या, उपदेशे जननासिक इत्यनेन वक्तव्या। तर्हि इति संज्ञा एव नास्ति यदि तर्हि उदित्वमपि नास्ति, उदित्वं यदि नास्ति तर्हि कथयति उदित्वाभावात् कथमिह सवर्णग्रहणम् इति चेत् न सवर्णग्रहणमपि तर्हि अत्र न स्यात् इति यदि भवान् शङ्कते तर्हि न शङ्कनीयम्। कुतः कथयति चोः इति उकारान्तग्रहणसामर्थ्यादेव तत्र उकारस्य इत्वाभ्यनुज्ञानात्। सूत्रे चोः इति उकारान्तग्रहणं कृतं खलु, तद्ग्रहणसामर्थ्यादेव तत्र उकारः यः वर्तते तस्य इत्वं मन्तव्यम् इति संज्ञा भवति, अथवा इति संज्ञा अस्ति इति ज्ञायते। एवं खलु। कथयति अन्यथा चः कुः इत्येव ब्रूयात् वा न वा।
चकारस्य एव कव कुत्वम् अपेक्षितं यदि अभविष्यत् तर्हि चः कुः इत्येव वदति स्म। एवं खलु। तथापि तत्र उकारः पठितः इति कृत्वा तत्र तदेव न उकारान्तग्रहणसामर्थ्यादेव तत्र उकारस्य इत् संज्ञा अवगन्तव्या। इत् संज्ञा यदि एवं रीत्या अभ्युपायेन इत् संज्ञा यदि तत्र साध्यते तर्हि सः स्वसवर्णानामपि ग्रहणं करोत्येव। एवं किल। चोः कुः अनयोः मध्ये कुः यः अस्ति सः उपदिष्टः भवति। चोः इति तस्य स्थाने इत्युक्तं। तत् स्थाने नाम सः क्व वर्तते इति चेत् सः तु धातुषु दृश्यते खलु। प्रकृते चोः इति नाम चु इति यः वर्तते तस्य उपदेशत्वं नास्ति। विधीयमानत्वेन उपदेशत्वं नास्ति। वस्तुतः चोः इति सूत्रम् उपदेशभूत एव। एवं खलु। विधीयमानत्वेन उपदेशत्वं नास्ति। वा न वा। अतः इतसंज्ञायै अपि अत्र समस्या नास्ति भोः इति अस्य एतेन कश्चन विचारः अत्र उपस्थापितः। तर्हि अत्र पश्यन्तु, चिन्तनम् इतोपि कुर्वन्तु। उद्ग्रन्थे अपि अयं विचारः अस्ति वा इत्यपि एकवारं द्रष्टव्यम्। यतोहि चोः कुः इति उपदेशत्वं तु अस्ति एव खलु। यदि अस्य इतसंज्ञया भाव्यं तर्हि अनुनासिकेनापि एतेन उकारेण भाव्यं भवत्येव च। नाम चोः इत्यत्र मूलशब्दः यः अस्ति सः चु इति, तस्य उकारः अनुनासिकः। अत एव उपदेशे जनुनासिक इत्यनेन इतसंज्ञा अस्माभिः उच्यते। एवं किल। परन्तु उपदेशाभावः इति यदुच्यते नाम उकारस्य उपदेशाभावः इति, तत्तु कथमुच्यते इति विषयः अस्ति चिन्तनीयः। सूत्रे एव तस्य ग्रहणसामर्थ्यात् उपदेशत्वं भवति खलु। आम्, चुः अत्र विधीयमानः नास्ति, सः स्थानी अस्ति। चोः स्थाने कुः इति भवति इति अङ्गीकुर्मः। उपदेशत्वं वर्तते, परन्तु अनुनासिकत्वं वा अननुनासिकत्वं वा अस्ति वा अस्य इति अंशः अत्र विचारणीयः भवितुमर्हति। वा न वा। अन्यस्तु विशेषः इतोपि उद्ग्रन्थे अत्र अनुसन्धेयः इति अहं चिन्तयामि। महाभाष्ये अथवा उद्ग्रन्थादिषु अयं विचारः नास्ति यदि तर्हि अयं विचारः शक्यः त्यक्तुं तिरस्कर्तुं वा। यतोहि सूत्राणि उपदेशभूतानि एव खलु। अत्र उपदेशः अस्ति एव खलु इति अहं चिन्तयामि। विशेषस्तु अत्र द्रष्टव्यः। भवतु नाम। अग्रे यद्यपि एतेनापि तत्र इदमेव प्रतिपादितं किं नाम उकारान्तग्रहणसामर्थ्यादेव तत्र उकारस्य इत्व अभ्यनुज्ञानात्। इत्वं तत्र अवगम्यते। कुतः? उकारग्रहणसामर्थ्यात् अवगम्यते नाम अवगमनानन्तरं वा साधिता इति संज्ञा। ततः परम् अणुदितसूत्रस्य प्रवृत्त्या सर्वेपि अत्र गृहीताः भवन्ति एव किल। परन्तु उपदेशाभावात् इति यदुक्तम् आरम्भे तत् किञ्चित् द्रष्टव्यम्। उपदेश आद्योच्चारणमित्येव खलु उच्यते। उपदेशभूतान्येव च इमानि सूत्राणि। इतसंज्ञायाः च प्रयोजनमपि अत्र अस्ति। अतः प्रयोजनवशात् इतसंज्ञा मन्तव्या एव। उदितत्वम् अस्य मन्तव्यमेव। उदित्वम् अस्य मन्तव्यमेव।
आम्, यत्र इतसंज्ञायाः प्रयोजनं न भवति तत्र तु उच्चारणसामर्थ्यात् तत्र इतसंज्ञा नास्ति इति कथयामः। यतः हलन्त्यम् इत्यत्र अम् इति म अन्ते श्रूयते, तथापि तस्य उपदेशभूतस्यापि अन्त्यस्य मकारस्य इतसंज्ञा न भवति। कुतः? प्रयोजनं किमपि नास्ति। अय आय अव आव इत्यादिषु अपि अन्ते विद्यमानानां हल् वर्णानाम् इतसंज्ञां वयं न कुर्मः। कुतः? प्रयोजनं किमपि नास्ति। इतसंज्ञा तत्रैव आश्रीयते यत्र किञ्चन प्रयोजनं भवति। एवं वा न वा इत्यस्ति विषयः। अस्तु, अग्रे कथयति कुत्वमिति। इति कुत्वं कः शब्दः स्वीकृतः? सुयुजशब्दः स्वीकृतः। शोभनः च अयं युङ् च समासः क्रियते सुयुज्, तत्र नुं न भवति। कथयति सुयुजशब्दे जकारस्य कुत्वं गकारः, च छ ज तृतीयः, क ख ग तस्य स्थाने तृतीयः एव गकारः आगच्छति। कथयति घोषसंवारनादाल्पप्राणसाम्यात्, नाम जकारः घोषः वर्तते, संवारः वर्तते, नादः वर्तते, अल्पप्राणः वर्तते, अतः तस्य स्थाने तादृशः एव कवर्गात् घोषः, संवारः, नादः, अल्पप्राणश्च गकारः एव आगच्छति इति एकं कारणं। कथयति यथासङ्ख्यसूत्राच्च इति भावः। यथासङ्ख्यमनुदेशसमानम् इति सूत्रं पुरस्कृत्य च, एवं खलु, तत्र गकारः एव आगच्छति, एवं खलु। अतः सुयुग् इति तत्र रूपं सिद्धं भवति। एवं किल। अग्रे उच्यते ननु इह क्विन् प्रत्ययस्य इत्येव कुत्वं कुतो न स्यात् वा न वा? क्विन् प्रत्ययस्य कुः किमुक्तं? क्विन् प्रत्ययः यस्मात् विहितः तस्य कवर्गान्तादेशः स्यात् पदान्ते। तेनैव अत्र कुत्वं कुतः न विहितः अथवा कुतो न स्यात्, एवं किल। कथयति यद्यपि सुपूर्वात् युजेः, नाम सूपदर्भपूर्वक युज् इति धातुः यः वर्तते, सत्सु दुषद् इत्यादि सूत्रेण क्विपि क्विप् विधीयते, सुयुज् क्विप्। उपपदसमासः अत्र भवति, उपपदमतिङ् इति पठनीयमस्ति अग्रे अस्माभिः समासेषु। कथयति सुयुज् शब्दः न क्विन्नन्तः अयं। सुयुज् शब्दः यः वर्तते सः क्विन्नन्तः नास्ति, एवं खलु। अयं तु क्विबन्तः वर्तते, अत्र सत्सु दुषतुः इति क्विप् आश्रितः वर्तते। कुतः कथयति निरुपपदात् युजेः क्विन् इति अनुपदमेव उक्तत्वात्, नाम उपपदरहितात् युज् धातुः यः भवति तस्मात् क्विन् भवति। क्व? युज् इत्यत्र एव, तत्रैव क्विन् प्रत्ययस्य कुः इत्यस्य प्रवर्तते, अत्र तु क्विब् आश्रितः। अतः अत्र प्रत्ययभेदः वर्तते इति कृत्वा क्विन् प्रत्ययस्य कुः इत्यनेन कुत्वं भवितुं नार्हति। तर्हि किं कर्तव्यं? तर्हि चोः कुः इति आरब्धः, चोः कुः इति सूत्रम् आरब्धम् इति भावः। यद्यपि, नाम यद्यपि एवमस्ति सर्वं, तथापि कथयति क्विन् प्रत्ययः यस्मात् इति बहुव्रीह्याश्रयणात् सम्प्रति क्विबन्तत्वेपि अनेनैव कुत्वम् इत्यत आह। नाम क्विन् प्रत्ययः यस्मात् इति बहुव्रीह्याश्रयणात्, तत्र बहुव्रीहिः आश्रितः वर्तते। सम्प्रति क्विबन्तत्वे अपि, नाम क्विबन्तत्वम् अस्ति प्रकृते, अनेन एव कुत्वम्, अनेन केन? चोः कु इत्यनेन एव कुत्वम् इत्यतः क्विन् प्रत्ययस्य इति कुत्वस्य असिद्धत्वात् इति। मूले उक्तं खलु, किमुक्तं? क्विन् प्रत्ययस्य इति कुत्वस्य असिद्धत्वात्।
इति कुत्वं नाम चोः कु इत्यनेन कुत्वं कुतः क्विन् प्रत्ययस्य कुः इति कुत्वस्य असिद्धत्वात् कथयति। तथा च अत्र चोः कुः इत्येव न्याय्यमिति भावः। एवं खलु क्विन् प्रत्ययस्य पश्यन्तु 62तमं सूत्रं वर्तते। चोः कुः इति 30तमं सूत्रं वर्तते तस्मिन्नेव पादे अष्टमाध्यायस्य द्वितीये पादे। त्रिपाद्यामपि पूर्वं प्रति परशास्त्रं यद् भवति तत् असिद्धं भवति। अतः चोः कुः असिद्धत्वात् अत्र न प्रवर्तते। नैव क्विन् प्रत्ययस्य कुः इति असिद्धत्वात् अत्र न प्रवर्तते, परन्तु चोः कुः इत्येव प्रवर्तते। परन्तु एका स्पष्टता अत्र इतोपि कर्तव्या वर्तते। गतपङ्क्तिं पुनः गच्छामः। यद्यपि इत्यतः पश्यन्तु पुनः। यद्यपि सुपूर्वात् युजेः सत्सु इति क्विपि उपपदसमासे युजशब्दः न क्विन्नन्तः अयं नाम क्विन्नन्तः नास्ति। निरुपपदात् युजेः क्विन् इति अनुपदमेव उक्तत्वात् कथयति। तथापि क्विन् प्रत्ययः यस्मात् इति बहुव्रीहि आश्रयणात् सम्प्रति कुबन्तत्वे अपि अनेन एव कुत्वं नाम सुयुजि इति शब्दः कुबन्तः स्यात् नाम सत्सुदुषि इत्यनेन, परन्तु तत्र तस्य एकदेशः युजि इति तादृशः वर्तते यस्मात् क्विन् अपि क्वचित् विहितः वर्तते युङ् इत्यादिषु एवं किल। अतः सुयुज् इत्यत्र विद्यमानः यः युज् वर्तते तस्मात् नाम बहुव्रीहि अर्थम् आदाय यदि पश्यामः तर्हि तस्मात् क्विन् अपि क्वचित् विहितः भवति। सः यदि इदानीं समासे अपि अत्र आगत्य पतितः वर्तते तस्य कुबन्तत्वम् अस्ति चेदपि कुत्वं क्विन् प्रत्ययस्य कुः इत्यनेन भवितुम् अर्हति, क्लेशो नास्ति। तथापि सूत्रक्रमन्याय्यत्वं यदि पश्यामः तर्हि तत्र तु चोः कुः इत्यनेन एव कुत्वं वक्तव्यं। क्विन् प्रत्ययस्य कुः इत्यस्य तु असिद्धत्वं भवति। सम्यक्। यावत् अहं चिन्तयामि क्विन् प्रत्ययस्य कुः इदानीं पश्यन्तु सु उपसर्गपूर्वक युज् इति धातोः क्विन् प्रत्ययः सत्सु दुषदृः इत्यनेन विहितः। तत्र यः युज् वर्तते सः युज् तस्मिन् समये क्विन्नन्तः नास्ति। आं स्वातन्त्र्येण यदा युज् प्रयुक्तः तदा तु तस्य क्विन्नन्तत्वं वर्तते नाम ऋत्विक् इत्यत्र सूत्रनिपातनवशात् तु क्विन्नन्तं वर्तते, परन्तु प्रकृते उपपदसमासः यः अस्ति तत्र तु कुबन्तत्वमेव वर्तते। अतः कुबन्तत्वाश्रयणेन क्विन् प्रत्ययस्य कुः इत्यस्य प्रवृत्तिः न भवति। कुतः क्विन्नन्तत्वाभावात्। अतः चोः कुः इत्यस्य एव तत्र प्रवृत्तिः कर्तव्या इति चिन्तयामि। तथापि यद्व्याख्यानं पूर्वम् अथवा एतेन यद् कृतं वर्तते नाम युज् इति क्वापि यदि क्विन्नन्तः अस्ति तत्र बहुव्रीहि अस्ति खलु क्विन् प्रत्ययः यस्मात् तादृशः एव युज् अत्र समासेऽपि वर्तते इति कृत्वा अयं कुबन्तः अस्ति चेदपि क्वचित् वा क्विन्नन्तः एषः वर्तते इति कृत्वा अत्र क्विन् प्रत्ययस्य कुः इत्यस्यापि अवसरः अथवा निमित्तानि लभ्यन्ते इति कृत्वा तेनापि कुत्वं भवितुम् अर्हति इति। तथापि तेन न क्रियते न्याय्यत्वात् चोः कुः इति एतस्य दृष्टौ क्विन् प्रत्ययस्य कुः इति असिद्धत्वात् चोः कुः इत्यस्य एव प्रवृत्त्या एतादृशव्याख्याने मानं तु द्रष्टव्यं प्रमाणं। यदि व्याख्याता कथयन् अस्ति उदग्रन्थस्थप्रमाणं द्रष्टव्यं। शेखरादिषु अपि इत्थम् उक्तम् अस्ति वा इति तु द्रष्टव्यं भाष्ये वा। अस्तु। सुयुग् इति मूले तत्र रूपद्वयं दत्तं खलु प्रथमाविभक्तेः एकवचने सुयुग् कथयति वावसाने इति चर्त्वविकल्पः कुत्वानन्तरं गकारः लब्धः खलु तस्य गकारस्य वावसाने इत्यनेन विकल्पेन चर्त्वं भवति। गकारस्य ककारः आयाति सुयुग्
सुयुग् इति च सिद्ध्यति। एवं किल। इदानीम् अत्र आम् अन्योपि कश्चन विषयः। तर्हि तत्र आदौ वयं सुयुक् द्विवचने सुयुजौ सुयुजः इति उक्तं। अन्यानि अपि रूपाणि अस्य अत्र यानि भवन्ति तानि अपि सकृत् पश्यामः। प्रथमाविभक्तिः कथं? सुयुक् सुयुग्, सुयुजौ सुयुजै सुयुजः। सम्बोधने कथं? हे सुयुक् हे सुयुग् हे सुयुजौ हे सुयुजः। द्वितीया सुयुजं सुयुजौ सुयुजः। तृतीया सुयुजा सुयुग्भ्यां सुयुग्भिः। चतुर्थी सुयुजा सुयुजे सुयुग्भ्यां सुयुग्भ्यः। पंचमी सुयुजः सुयुग्भ्यां सुयुग्भ्यः। षष्ठी सुयुजः सुयुजोः सुयुजां। सप्तमी सुयुजि सुयुजोः सुयुक्षु। एवं खलु। कुत्वं तदनन्तरं चर्त्वं। चोः कु इति कुत्वं ततः खरिचेति चर्त्वम् इति भावः। अतः सुयुक्षु इति तत्र रूपं भवति। एवं किल। अग्रे कथयति आम् ननु युक् इत्यपि रूपं कथं युक् इत्यपि रूपम् इष्टं कथं सिद्ध्येत्? पश्यन्तु, सुयुक् इति तु साधितं, तत्र नुं न भवति। युङ् इति साधितं, तत्र नुं भवति। परन्तु एकं रूपम् अस्ति नुं रहितं, किं? युक्। तद्रूपम् इष्टं कथं सिद्ध्येत्? नाम कथं तस्य सिद्धिः स्यात्? कुतः? क्विनि नुमि युङित्येव पत्तेः। नाम क्विन् यदा परतः भवति तदा नुं भवत्येव युजेरसमासे इत्यनेन। अतः युङ् इत्येव रूपं भवेत्। ङकारान्तं कवर्गपञ्चमान्तं कवर्गप्रथमान्तं युक् इति तद्रूपं कथं स्यात्? तर्हि सर्वादौ तु बुद्धौ अत्र एषा बुद्धिः भवतु यत् कवर्गान्तं युक् इत्यपि रूपम् अस्ति। तस्य इदानीं युक्त्या सिद्धिः क्रियमाणा वर्तते। कथयति न च आदौ तत्र तदेव केचन पक्षाः पूर्वपक्षाः उपस्थाप्यमानाः वर्तन्ते। ततः परिहारोऽपि वक्ष्यते। कथयति न च ऋत्विक् इत्यादिसूत्रे नाम ऋत्विक् दध्रिक् स्रग् गुण्यगञ्च युजुगुञ्चाञ्च युजेरसमासे इति सूत्रे च युजि इति इकारविशिष्टस्य एव निर्देशात् युजसमाधौ इति दैवादिकस्य अकारान्तस्य अग्रहणात् एकः अन्यः अपि धातुः वर्तते। कः? युजसमाधौ। युजेरसमासे इत्यत्र तु युजिर् धातुः गृहीतः। तत्रापि यद्यपि इर् इति संज्ञावाच्याम् इर् इत्यस्य लोपः एव भवति। ऋत्विक्दध्रिक् इत्यत्रापि स एव धातुः गृहीतः भवति। परन्तु अन्यः एकः धातुः कः? युजसमाधौ। कथयति अकारान्तस्य अग्रहणात् ऋत्विक्दध्रिक्स्रग् दिगूढनिगञ्च युजि कृञ्चान् तत्र युजि इति इकारान्ततया तत्र दृश्यते धातुनिर्देशः। सः इति संज्ञकः एव गच्छति। युजेरसमासे इत्यत्रापि तथैव वर्तते। धातुस्तु जकारान्तः एव, परन्तु इकारसहितस्य तत्र निर्देशः कृतः वर्तते। युजसमाधौ इत्यत्र अकारसहितः यः धातुः वर्तते तस्य तु ग्रहणमत्र न दृश्यते। कथयति ततः क्विप् च इति क्विपि नुमभावे कुत्वे। एवं खलु। युक् इति सिद्ध्यति इति वाच्यं। न च इत्यतः आरब्धं खलु। नाम न च
तदेव ऋत्विक् इत्यादि सूत्रे पुनः पश्यन्तु पङ्क्तिं युजेरसमासे इति सूत्रे च युजि इति इकारविशिष्टस्य एव निर्देशात् युजसमाधौ इति दैवादिकस्य अकारान्तस्य अग्रहणात् नाम क्विनः विधानपक्षे अकारान्तः धातुः न गृह्यते इति कृत्वा तस्मात् युजसमाधौ इति दिवादिगणे यः धातुः वर्तते तस्मात् क्विप् च नाम क्विपि सति क्विपि च इति क्विपि नुमभावे नाम नुमः अभावे सति कुत्वे युक् इति सिद्ध्यति इति वाच्यं नाम युक् इति साधयितुं शक्यते इति न वक्तव्यम् इति पूर्वपक्षी कथयन् अस्ति यद्यपि इदं रूपम् अपेक्षितं युग् अपि अपेक्षितं परन्तु पूर्वपक्षी अत्र कथयन् अस्ति सम्यक् कुतः न वाच्यं तद् वयम् अग्रिमे पाठे द्रक्ष्यामः अद्यतनपाठः अत्रैव उपसंह्रियते मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते एवञ्च हलन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे एषः 35 पाठः समाप्तिं गतः नमः सर्वेभ्यः श्रोतृभ्यः।